मनोरथसिद्धिप्रद गणेशस्तोत्रम् स्कन्द उवाच नमस्ते योगरूपाय सम्प्रज्ञानशरीरिणे असम्प्रज्ञानमूर्ध्ने ते तयोर्योगामयाय च वामाङ्गभ्रान्तिरूपा ते सर्वप्रदा प्रभो भ्रान्तिधारकरूपा वै बुद्धिस्ते दक्षिणाङ्गके मायासिद्धिस्तथा देवो मायीको बुद्धिसङ्मितः तयोर्योगे गणेशाना त्वं स्थितोऽसी नमोस्तु ते जगद्रूपोऽगकारश्चाणकारो ब्रह्मवाचकः तयोर्योगे हि गणपो नाम तुभ्यं न चतुर्विधं जगत् सर्वं ब्रह्म तत्र तदात्मकं हस्ताश्चत्वार एवं ते चतुर्भुजनमोस्तु ते स्वसंवेद्यं च यद्ब्रह्मा तत्र खेलकरो भवान् तेन स्वानन्दवासि स्वानन्दपतये नमः द्वन्द्वं चरसि भक्तानां तेषां हृदि समास्थितः चौरवत्तेन ते भूद्वयि मूषको वाहनं प्रभो जगति ब्रह्मणि स्थित्वा भोगान्भुङ्क्षि स्वयोगगः जगद्बिब्रह्मतिस्तेन चेष्टितम् ज्ञायतेन चौरवद्भोगकर्तात्वम् तेन ते वाहनं परम् मूषको मूषकारूढो हेरम्भाय नमो नमः किं स्तौमि त्वाम् गणाधीशा परम् वेदादयो ययुः शान्तिमतो देवं नमाम्यहम् इति स्तोत्रं समाकर्ण्या गणेशस्तमुवाचः वरं वृणुमहाभागा दास्यामि दुर्लभं ह्यपि त्वया कृतमिदं स्तोत्रं योगशान्तिप्रदं भवेत् मयि भक्तिकरं स्कन्द सर्वसिद्धिप्रदं तथा यं यम यमिच्छसि तं तं वै दास्यामि स्तोत्रयन्त्रितः पठते शृण्वते नित्यम् कार्तिकेयविशेषतः इति श्रीमुद्गणपुराणे मनोरथसिद्धिप्रदं नाम गणेशस्तोत्रं सम्पूर्णम्